अथ एकोनषष्टितमः सर्गः। अथाश्रमादुपावृत्तमन्तरारघुनन्दनः परिपप्रश्च सौमित्रिं रामो दुःखार्तितं पुनः। तमुवाच किमर्थं त्वमगतोपास्य मैथिलीं यथा सा तव विश्वासाध्वनि विरहिता मया। दृष्ट्वैवाभ्यागतं त्वां मे मैथिलीं त्यज्य लक्ष्मण शङ्कमानं महत्पापं यत्सत्यं व्यथितं मनः। स्फुरते नयनं सव्यं बाहुश्च हृदयं च मे दृष्ट्वा लक्ष्मणदूरे त्वां सीताविरहितं पथि। एवमुक्तं तु सौमित्रिर्लक्ष्मणः शुभलक्षणः भूयो दुःखसमाविष्टो दुःखितं राममब्रवीत्। न स्वयं कामकारेण तां त्यक्त्वाहमिहागतः प्रचोदितस्तयैगोग्रैस्त्वत्सकाशमिहागतः। आर्येणेव पराकृष्टं हासीति लक्ष्मणेति च परित्राहीति यद्वाक्यं मैथिल्यास्तश्रुतिं गतं। सा तवार्तस्वरं श्रुत्वा तव स्नेहेन मैथिलीं गश्च गश्चेति मामाह रुदन्ती भयविह्वला। प्रचोद्यमानेन मया गश्चेति बहुशस्तया प्रत्युक्ता मैथिली वाक्यमिदं त्वत्प्रयत्य मायान्वितम्। न तत्पश्याम्यहं रक्षो यथस्य भयमावहेतु निर्वृता भव नास्त्येतत्केनाप्येतदुदाकृतं। विकर्हितं च नीचं च कथमार्योऽभिधास्यति त्राहीति वचनं सीते यस्त्राही त्रिदशानपि। किं निमित्तं तु केनापि भ्रातुरालम्भ्यमेश्वरम् राक्षसेनीरितं वाक्यं त्राहि त्राहीति शोभने। विस्वरं व्याकृतं वाक्यं लक्ष्मण त्राहि मामिति स भवत्या व्यथा कार्या कुनारी जनसेविता। अलं वैक्लव्यमालम्ब्य स्वस्था भवनिरुत्सुका न सोऽस्ति त्रिषु लोकेषु पुमान् त्वयि राघवं रणे। जातो वा जायमानो वा संयुगे यः पराजयेतु न चैयो राघवो युद्धे दैवैः शक्रपुरोगमैः। एवमुक्ता तु वैदेही परिमोहितचेतना उवाचास्रूणि मुश्चन्ति दारुणं मामिदं वचः। भावो मयि तवात्यर्थं पाप एव निशिवेशितः विनष्टे भ्रातरि प्राप्तुं न च त्वं मामवाप्स्यसि। सङ्केताद्भरतेन त्वं रामं समनुगच्छसि क्रोशन्तं हि यथात्यर्थं नैवमभ्यवपत्यसे। रिपुः प्रच्छन्नचारी त्वं मदर्थमनुगच्छसि राघवस्यान्तरप्रेप्सुस्तधैनं नाभिपस्त्यते। एवमुक्तो हि वैदेह्या संप्रवक्तलोचनः क्रोधात् प्रस्फुरमाणोष्ट अस्रमादभिनिर्गतः। एवं ब्रुवाणं सौमित्रिं रामः सन्तापमोहितः अब्रवीदुष्कृतं सौम्यतां विनाय त्वमागतः। जानन्नपि समर्थं मां रक्षसां विनिवारणे अनेन क्रोधवाक्येन मैथिल्या निस्पृतो भवान्। न हि ते परितुष्यामि त्यक्त्वा यद्यासि मैथिलीं क्रुद्धाय क्मरुषं श्रुत्वा तां विहाय त्वमागतः। सर्वथा त्वविनीतं ते सीतया यत्प्रचोदितः क्रोधस्य वशमापन्नो न करोत्शासनं मम। असौ हि राक्षसस्येति शरीराभिहतो मया मृगरूपेण येनाहमाश्रामादपवाहितः। विकृष्य चापं परिधाय सायकं सलीलबाणेन च ताडितो मया
మార్గిం తనుం త్యజ్య సవిక్లవస్వరో బభూవ కేయూరధరస్త రాక్షసః శరాకతేనైవ తథాత్తయా గిరా స్వరం సమాలంభ్య సుధూరసుస్రవం ఉదాకృతం తద్వచనం సుదారుణం త్వమాగతో येन విహాయ మైథిలీం ఇత్యార్షే శ్రీమద్ రామాయణే వాల్మీకియే ఆదికావ్యే అరణ్యకాండే 59తమः సర్గः।